त्वयि विगरणलोले बालजाले प्रलम्ब प्रमथनस विलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषीकाक्यमीषां बभूवुः अनधिगतनिदाघ क्रौर्यबृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मतापप्रसरविसरदम्बस्य कुलास्तम्भमापुः तदनु सकसखायै दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवतीः सर्वतोऽग्निर्जजृम्भे सकलहरितिदीप्ते घोर भाङ्गारभीमे शिखिनि विगतमार्गा अर्धदग्धायि वार्ताः अगग भुवन बन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयद्वम् दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनुदवदघनोऽसौ कुत्र मुञ्जाटवीसा सपदि बभृतिवेते हन्त भाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो भद्धनानाविलासः पुनरपि विपिनान्ते प्राचरपाटलादिप्रसवनिकरमात्र ग्राह्य घर्मानुभावे त्वयि विमुखमिवोचैः तापभारं वहन्तं तव भजनवदन्तः पङ्कमुच्चोषयन्तम् तव भुजवदुदञ्जद्भूरि तेजप्रवाहम् तपसमयमनैषीर्यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुस्तुल्य भाभिः विगसतमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुकरेषु स्वैरवासी व्यनैषीः कुकरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदधनुभेजे देवगोवर्धनोऽसौ अथ च रदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनां ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्।